श्रीमान नारायणीयम 78వ దశకం శ్రీకృష్ణునకు రుక్మిణి సందేశము త్రిదశవర్ధకివర్ధితకౌశలమ్ త్రిదశదత్త సమస్తవిภูతిమత జలధిమధ్యగతం త్వమభూషయో నవపురంవపురంచితరోచిశా ददुषिरेवत भूभृतिरेवतीं हलभृतेतनयां विधिशासनात् महितमुत्सवघोषमपुपुषः समुदितैर्मुदितैः सह यादवैः अथ विदर्भसुतां खलु रुक्मिणीं प्रणयिनीं त्वयि देवसहोदरः स्वयमतिसतचेदिमहीभुजे स्वतमसाप्तमसाधुमुपाश्रयन् चिरद्धृतप्रणया त्वयि बालिका सपदि काङ्क्षितभङ्गसमाकुला तव विवेदयितुं द्विजमादिशत् स्वकदनं कदनङ्गविनिर्मितं द्विजसुतोऽपि च तूर्णमुपाययौ तव पुरं हि दुराशदुरासदं मुदमवाप च सादरपूजितः स भवता भवतापहृता स्वयं स च भवन्तमवोचतकुण्डिने नृपसुता खलु राजति रुक्मिणी त्वयि समुत्सुकया हितया प्रहितोऽस्म्यहम् तव हृतास्मि पुरैव गुणैरहम् हरति मां किल चेदिर्नुपोऽधुना अयि कृपालय पालय मामिति प्रजगदे जगदे कपते तया अशरणां यदि मां त्वमुपेक्षसे सपदि जीवितमेव जहाम्यहम् इति गिरासुतनोरतनोद्भृशं सुहृदयं हृदयं तव कातरम् अकथयस्त्वमथै न मये सखे तदधिका मम मन्मथ वेदना नृपसमक्षमुपेत्य हराम्यहं तदयितां दयितामसि तेक्षणाम् प्रमुदितेन च तेन समं तदा रथगतो लघुकुण्डिन मे इवान् गुरुमरुत्पुरनायकमे भवान् वितनुतां तनुताम् अखिलापदां रुक्मिणी संदेशमु अनु डब्बति एमिदव दशकं समाप्तं नारायण नारायण गो श्रीमन्नारायण नारायण गोविन्द नारायण नारायण गोविन्द लक्ष्मी नारायण नारायण गोविन्द